శ్రీ శివాపరాధ క్షమాపణ స్తోత్రం. ఆదౌ కర్మ ప్రసంగాత్ కలయతి కలుషం మాతృకుక్షౌ స్థితం మాం విణ్మూత్రామేధ్యమధ్యే కథయతి నితరాం జాఠరో జాతవేదా యద్యద్వై తత్ర దుఃఖం యథయతి నితరాం శక్యతే కేన వక్తుం क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। बाल्ये दुःखातिरेकान्मललुलित वपुः स्तन्यपाने पिपासुः नो शक्यश्चेन्द्रियेभ्यो भवमलजनिता जन्तवो मां तुदन्ति नानारोगातिदुःखाद्दुरित परवशशङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। प्रौढोऽहं यौवनस्थो विषयविषधरैः पञ्चभिर्मर्मसन्धौ दष्टो नष्टो विवेकः सुतधनयुवति स्वादु सौख्ये निषण्णः शैवी चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो। वार्धक्ये चेन्द्रियाणां विकलगतिमतश्चाधिदेहाधितापै प्राप्तैरोगैर्वियोगैर्व्यसनकृशतनुः ज्ञप्तिहीनं च दीनं मिथ्यामोहाभिलाषैर्भ्रमति मम मनो धूर्जटेर्ध्यानशून्यं क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो। स्नात्वा प्रत्यूषकाले स्नपनविधिविधौ नाकृतं गाङ्गतोऽयं पूजार्थं वा कदाचित् बहुतरगहने अखण्डबिल्वीदलानि नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैस्त्वदर्थं क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो। दुग्धैर्मध्वाजयुक्तैरधिगुडसहितैः स्नापितं नैव लिङ्गं नो लिप्तं चन्दनाद्यैः कनकविरचितैः पूजितं सप्रसूनैः धूपैः कर्पूरदीपैर्विविध रसयुतैर्नैव भक्ष्योपहारैः क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो। नो शक्यं स्मार्तकर्म प्रतिपदगहने प्रत्यवायाकुलाढ्ये श्रौते वार्ता कथं मे द्विजकुलविहिते ब्रह्ममार्गानुसारे ज्ञाते तत्त्वे विचारे श्रवणमनुनयः को निधिध्यासितव्यः क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो। ध्यात्वा चित्तैः शिवाख्यं प्रचुरतरधनं नैव दत्तं द्विजेभ्यो हव्यं ते लक्षसङ्ख्या हुतवः वदनेनार्पितं बीजमन्त्रैः नो दत्तं गाङ्गतीरे व्रतपरिचरणे रुद्रजाप्यं न जप्तं क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो। नग्नौ निस्सङ्गशुद्धिस्त्रिगुणविरहितध्वस्तमोहान्धकारो नासाग्रे न्यस्तदृष्टिर्विदितभवगुणेनैव दृष्टिः कदाचित् उन्मत्तावस्थया त्वां विदितगतमतिः शङ्करं न स्मरामि क्षन्तव्यो मे पराध शिव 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 भो श्रीमहादेव शम्भो।
स्थित्वा स्थाने सरोजे प्रणवमयमरुत्कुम्भिते सूक्ष्ममार्गे शान्ते दान्ते प्रलीने प्रकटितगहने दिव्यरूपे शिवाख्ये लिङ्गाग्रे ब्रह्मवाक्ये सकलगततनौ शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो हृद्यं वेदान्तवेद्यं हृदय सरसिजे दीपमुद्यत्प्रकाशम् सत्यं शान्तस्वरूपं सकलमुनिमनः पद्मषण्डैकवेद्यं जाग्रत्स्वप्ने सुषुप्तौ त्रिगुणपदहृतं शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो चन्द्रोद्भासितशेखरे स्मर हरे गङ्गाधरे शङ्करे सर्पैर्भूषितकर्णकण्ठकुहरे नेत्रोद्धवैश्वानरे दन्तत्वकृतसुन्दराम्बरधरे त्रैलोक्यसारे हरे मोक्षार्थं कुरु चित्तवृत्तिममलां मन्त्रैस्तु किं कर्मभिः किं ज्ञानेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किं वा पुत्रकळत्रमित्रपशुभिर्देहेन गेहेन किं ज्ञात्वैतत्क्षणभङ्गुरं सपदि हि त्याज्यं मनो दूरतः स्वात्मानं गुरुवाक्यतो भज मनः श्रीपार्वतीवल्लभम् पौरोहित्यं रजनिचरितं ग्रामणित्वं नियोगो माठापत्यं ह्यनृतवचनं साक्षिवादः परान्नं ब्रह्मद्वेषः खलु जनरतिः प्राणिनां निर्दयत्वं मा भूद्देवो मम पशुपते जन्म जन्मान्तरेषु आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनं प्रत्यायान्ति गताः पुनर्न दिवसाः कालो जगद्भक्षकः लक्ष्मीतोयतरङ्गभङ्गचपला विद्युच्चलं जीवितं तस्मान् मां करुणाकरः करुणया त्वं रक्ष रक्षाधुना इति श्रीमदादिशङ्कराचार्य विरचित श्री शिवापराध क्षमापण स्तोत्रम्।